महागणाधिपतये नमः। श्री सीता लक्ष्मण भरत शत्रुघ्न आंजनेय सहित श्रीरामाय नमः। श्री गुरुभ्यो नमः। अपवित्र पवित्रो वा सर्वापसंगतोऽपि वा यस्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरशुचिः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्ष। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। उद्दिपर्तिकुलक्षीरवार्धिसोमं विवेकिनं श्रीवत्सगोत्रसञ्जातं पद्माकरं गुरुं भजे। श्रीगुरुदम्पत्योः पादाभिवन्दनं करिष्याम्यहम्। ॐ भूः ॐ भुवः ॐ सुवः ॐ महा ॐ जनः ॐ तपः ॐ सत्यं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सोऽहं श्रीशुभे शोभने मुहूर्ते श्रीमहाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुव्यप्रदेशे कृष्णागोदावर्योः मध्यप्रदेशे तेलङ्गानाप्रान्ते हैदराबादनगरे वनस्थली ग्रामे समस्तदेवता ब्राह्मण हरिहर गुरुशरणसन्निधौ मम लक्ष्मीनिवासगृहे अस्मिन् वर्तमानविहारिकचन्द्रमानेन श्रीशुभकृत्नाम संवत्सरे उत्तरायणे हेमन्तऋतौ पुष्यमासे कृष्णपक्षे अष्टम्यां तिथौ भानुवासरे चित्तानक्षत्रे सुकर्मयोगे कौलवाकरणे मम उपात्त समस्तधृतेक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचंद्र प्रसाद सिद्ध्यर्थं श्रीरामचंद्र प्रसादेन धर्मार्थकाममोक्ष चतुर्विध पुरुषार्थफलसिद्ध्यर्थं इष्टकाम्यार्थसिद्ध्यर्थं सर्वपापक्षयार्थं श्रीगुरुदम्पत्योः आशीर्वादेन శ్రీమాన్ శ్రీమతః గోత్రము పేరు శ్రీమాన్ శ్రీమతः भारद्वाजगोत्रोद्भवस्य सुब्रह्मण्यशर्मनामधेयस्य धर्मपत्नी कनकदुर्गनामधेयवती अस्माकं सहकुटुम्बानां क्षेमस्थैर्यधैर्य विजय अभय आयुः आरोग्य ऐश्वर्य सर्वसौभाग्यसिद्ध्यर्थं सम्पूर्ण वाल्मीकि रामायणलेखनं करिष्ये। महागणाधिपतये नमः। श्री सीता लक्ष्मण भरत शत्रुघ्न आंजनेय सहित श्रीरामाय नमः। श्री गुरुभ्यो नमः। अपवित्र पवित्रो वा सर्वापसंगतोऽपि वा यस्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरशुचिः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्ष। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये।